प्रिय भक्तों नमस्कार। बोलिए गणपति बाप्पा मोरिया। बोलिए गणेश जी महाराज की जय। भक्तों, गणपति आप सभी का कल्याण करें ऐसी मन में इच्छा लेते हुए हम आपके लिए वेदों, पुराणों, उपनिषद और शास्त्रों से एक से एक श्रेष्ठ और सिद्ध मंत्र लेकर आते हैं और आपको बताते हैं। हम चाहते हैं कि आप उन्हें बारंबार सुने और आपका कल्याण हो। भगवान गणपति के बहुत आपने मंत्र सुने होंगे, लेकिन हमारे द्वारा बताए गए ये मंत्र शास्त्रोक्त हैं और शास्त्रों से जो मंत्र हम शोध करने के पश्चात लेकर आए हैं वो बहुत ही फलदायक होते हैं, क्योंकि वो सिद्ध मंत्र होते हैं। गुरुजी महाराज के द्वारा ये बताया गया है कि ये बहुत सिद्ध मंत्र हैं कि इनके सुनने मात्र से आपका जीवन बदल जाएगा। आपके जीवन में किसी भी प्रकार की कोई कमी नहीं रह जाएगी। धन धान्य से आपका जीवन परिपूर्ण होगा। रिद्धि सिद्धि बुद्धि सभी का बल आपको प्राप्त होगा और हर तरीके से आपका जीवन खुशहाल हो जाएगा। तो आइए आपको सुनाते हैं ये कल्याणकारी मंत्र, जिसमें गणपति महाराज की आराधना है। आप भी सुनिए और आराधन कीजिए भगवान गणपति जी का। तुम तुंग रूपम गगन पथिगतम व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारिं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारिं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारिं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारिं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारिं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारिं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारिं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारिं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारिं गलित
मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम्
तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम्
तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम् तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तानः क्लीं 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 करनारीं गलित मदमिल्लोलमन्तालिभालम्। जी भक्तों, ये शास्त्रों से निकाल कर लाया हुआ बहुत ही कल्याणकारी मंत्र है भगवान श्री गणेश जी महाराज का, और हम चाहते हैं कि आप इसे बारंबार सुनें और हमारे इस चैनल को सब्सक्राइब करें और शेयर करें, अधिक से अधिक लोगों तक पहुंचाएं और उनका भी कल्याण निश्चित करें। बोलिए गणपति महाराज की जय।